श्री गुरुभ्यो नमः। हरि ओम। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। तपस्वाध्यायशुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टतं वन्दे परिव्राट चक्रवर्तिनम्। वेद वेदांत अध्ययन शोध संस्थानं नवदेहली संस्कृत भारती उत्तर क्षेत्रम् इत्यनयोः संस्थयोः संयुक्त तत्वावधाने श्रीमद्भागवतानुसन्धानम् इति शीर्षकेण अयं चतुर्थः ज्ञानयज्ञ कार्यक्रमः प्रचलति। वयं सर्वे अत्र चतुर्थस्कन्धस्य कथानां श्रवणाय समवेताः। ये चात्र समवेताः भगवद्भक्ताः संस्कृत रसास्वाद रसिकाः भवद्भ्यः सर्वेभ्योऽपि स्वागतम् अहं व्याहरामि। ह्यस्तने अयं कार्यक्रमः आरब्धः, किन्तु तत्र बहवः विघ्नाः आसन्। यतः अनेके सज्जनाः श्रोतारः जानन्तः वा अजानन्तो वा म्यूट् न कृतवन्तः इति कारणेन कोलाहल ध्वनिः आत्राणञ्च शब्दः निरन्तरं भवति स्म। अनेन च कारणेन श्रोतॄणां वक्तुश्च मनः अवहितं न आसीत्। मनसः अवधानं ह्यस्तने न सिद्धम्। अतः भवत्सु पुनः निवेदयामि, कृपया म्यूट् कुर्वन्तु। सर्वेपि सावधानेन श्रोष्यामः। श्रीमद्भागवतस्य रसास्वादं कुर्मः इति आदौ विनिवेदयामि। चतुर्थस्कन्धस्य आरम्भे स्वायम्भुमनोः तिसृषु कन्यासु आकूतिः इति या पुत्री अस्ति तस्याः वृत्तान्तः मैत्रेयेण विदुरं प्रति श्रावितः। आकूतिं स्वायम्भुवमनुः रुचिप्रजापतये विवाहं करोति, कन्यादानं ददाति। तत्र कश्चन धर्मः तेन अनुष्ठितः स्वायम्भुवमनुना। स च धर्मः प्रायेण अपुत्रैः जनैः अनुष्ठीयते। येषां जनानां पुत्रसन्ततिः न भवति, केवलं कन्यासन्ततिः एव भवति। तेषां मनसि काचित् आशा भवति, मम कश्चन पुत्रः भूयात्। किन्तु अद्य यावत् पुत्रः न उत्पन्नः।
तदा किं कुर्वन्ति कन्यादान समये स्वपुत्र्यां यः पुत्रः जायते सः मत्पुत्रः भवेत् इति संकल्पं कृत्वा तत्र कन्यादानं कुर्वन्ति। अयं नियमः उच्यते पुत्रिका पुत्रधर्मः इति। स्वयंभूमनोः पुत्राः न सन्ति, पुत्रसन्ततिः नास्ति इति तु वक्तुं न शक्नुमः। यतः प्रियव्रतः उत्तानपादः इति द्वौ पुत्रौ स्तः, तथापि सः पुत्रिका पुत्रधर्मम् आश्रित्य कन्यादानं ददाति, कन्यां ददाति। तत्र धर्मः भगवान् साक्षात् यज्ञरूपेण तत्र अवतीर्णः भवति। महालक्ष्मीः दक्षिणा नाम्नी तत्र अवतरति। आकूतेः पुत्रं यज्ञनामक परमात्मानं स्वपुत्रेण स्वपुत्रत्वेन स्वीकरोति स्वायंभुवनुः। तत्र पुनः सः यज्ञनामकः भगवान् दक्षिणानाम्नीं महालक्ष्मीं पत्नीत्वेन स्वीकरोति। तत्र 12 पुत्रान् सः लभते। ते एव पुत्राः तुषिताः इति देवतानाम्ना ते प्रसिद्ध्यन्ति। तदनन्तरं स्वायंभूमनोः या देवहूतिः इति पुत्री आसीत्, तस्यां 9 कन्याः अजायन्त इति तृतीयस्कन्धे उक्तम्। 9 कन्यासु अन्यतमा अनसूया अत्रिमहर्षेः पत्नी। स च अत्रिमहर्षिः 100 वर्षाणि यावत् तपः करोति। तदा ब्रह्मा विष्णुः महेश्वरः एते त्रयः अत्रिमहर्षेः पुत्रत्वेन अवतीर्णाः भवन्ति। विष्णुः एव दत्तः इति नाम्ना, ब्रह्मणः आवेशेन विशिष्टः चन्द्रः, साक्षात् रुद्रदेवः एव दुर्वास महर्षि रूपेण अत्रिमहर्षेः पुत्रत्वेन अवतरन्ति। तदनन्तरं दक्ष प्रजापतये स्वायंभूमनुः स्वपुत्रीं प्रसूतिं दक्ष प्रजापतये ददाति। दक्ष प्रजापतेः 16 कन्याः उत्पद्यन्ते। तत्र सः 13 कन्याः यमधर्माय ददाति। 13 कन्यासु मूर्तिः इति काचन दक्ष प्रजापतेः पुत्री, तस्यां भगवान् नरनारायण रूपेण अवतरति इति प्रसिद्धं वर्तते। अनन्तरं एकां कन्यां 13 कन्याः यमधर्माय ददाति, एकां कन्याम् अग्नये ददाति, अपराञ्च पितृदेवताभ्यः ददाति, कनिष्ठां सतीदेवीं रुद्रदेवाय ददाति। तर्हि दक्ष प्रजापतेः जामाता भवति रुद्रः। कस्मिंश्चन प्रसंगे अनयोः दक्ष रुद्रयोः महान् कलहः जायते। यतः दक्ष प्रजापतिः दृप्तः आसीत्, अहंकार भूयिष्ठः आसीत्। यदा सः सभायां प्रविशति सर्वेपि उत्थाय स्वागतीकुर्वन्ति, किन्तु तत्र रुद्रदेवः एवं चतुर्मुखः, एतौ उत्थाय न स्वागतीकुरुतः। चतुर्मुखोऽपि तत्र न उत्तिष्ठति, न स्वागतीकरोति। किन्तु दक्ष प्रजापतेः अयं क्रोधस्य विषयः न आसीत्, किन्तु
यश्च स्वजामाता अस्ति रुद्रः सर्वेषां पुरतः यदि सः न मां सम्मानयति सभाजयति तत् मम कृते महत् अपमानम् इति सः चिन्तयति दक्ष प्रजापतिः रुद्रदेवाय शापं ददाति। रुद्रपक्षीयाः अपि दक्ष प्रजापतये एवं दक्ष प्रजापतेः ये अनुचराः सन्ति तान् शपन्ति इति एवं रीत्या तत्र शाप प्रतिशाप प्रसंगः समाप्तो भविष्यति। किन्तु रुद्रदेवः न किंचिदपि वचनं तदा वदति। अतः एव रुद्रदेवं सर्वेपि स्तुवन्ति निर्वैरं शान्तविग्रहं। न केनापि सः कलहं करोति, शान्तः भवति। निरन्तरं शान्तः भूत्वा सः ध्यानादि करोति इति रुद्रदेवस्य महिमा वर्तते। तः सः किंचिदपि कठोरवचनानि परुषवचनानि अनुक्त्वा ततः निर्गच्छति। एवं महान् समयः अतीतः, श्वशुरः जामातुः गृहं न गच्छति। जामाता रुद्रदेवः अपि श्वशुरस्य दक्ष प्रजापतेः गृहं प्रति न गच्छति। किन्तु दक्ष प्रजापतिः यदा सर्वेषां प्रजापतीनाम् अधिपतिः इति चतुर्मुखः उद्घोषणं कृतवान्, तदा दक्ष प्रजापतिः वाजपेय नामकं कंचन यागं कर्तुं प्रारभते। दक्ष प्रजापतिना आमन्त्रिताः सर्वे अपि दक्ष प्रजापतेः वाजपेय अध्वरं प्रति गच्छन्ति। किन्तु केवलं सतीदेवी दक्ष प्रजापतेः पुत्री आकाशमार्गे पश्यति अनेकानि विमानानि गच्छन्ति। केचन एवमेव पद्भ्यां गच्छन्ति। तान् पृष्टवती। महान् कोलाहलः दृश्यते। सर्वेपि कुत्र गमिष्यन्ति? ते कथयन्ति दक्ष प्रजापतिना वयं सर्वेपि आमन्त्रिताः। दक्ष प्रजापतिः वाजपेय नामकम् अध्वरं करोति, वयं सर्वेपि तत्र गच्छामः। तर्हि पितुः गृहं मया गन्तव्यम् इति सा रुद्रदेवं परिपृच्छति। रुद्रदेवस्य आज्ञां याचते। भवतः श्वशुरस्य गृहे महान् यज्ञः प्रचलति, वयमपि तत्र गच्छामः। एवं रीत्या तत्र सल्लापः प्रवर्तते इति अस्माभिः ह्यस्तने दृष्टम्। किन्तु रुद्रदेवः एतत् कथयति, अस्माकं कृते आमन्त्रणम् आह्वानं वा नास्ति, अतः अस्माभिः तत्र न गम्यते। तदा सतीदेवी कथयति, अवश्यम् अहमपि अङ्गीकरोमि, आमन्त्रणं विना कुत्रापि न गन्तव्यं। किन्तु ऊढायाः नार्याः भर्तुः गृहगमनं विना आमन्त्रणेनापि कर्तुं शक्यते। एका नारी विवाहिता अस्ति, भर्तुः गृहं गन्तव्यं चेत् मम भर्तुः सकाशात् आमन्त्रणं न आगतम्, अतः न गमिष्यामि। अहं मातुः गृहे एव वसामि। तत्र आषाढमासादिकं भवति खलु। तेषु दिवसेषु स्त्रियः मातुः गृहं प्रति गच्छन्ति। आषाढमासः समाप्तः, तथापि मम पत्युः आमन्त्रणं नागतम् इति कारणेन तत्र उपवेष्टुं न शक्यते।
आमन्त्रणं विनापि ते पत्युः गृहं प्रति गच्छन्ति। कदाचित् एवं भवति, आमन्त्रणं विनापि गन्तव्यं भवति। शिष्यः विना आमन्त्रणं गुरोः गृहं प्रति गच्छेत्, एष धर्मः सनातनः। एवं कश्चन सुहृत् वर्तते, सुहृदः गृहं प्रति गन्तुम् आमन्त्रणस्य आवश्यकता अस्ति वा? नास्ति एव। भर्तुः गुरोः देहकृतश्च केतनम्। एवमेव मातापित्रोः गृहं प्रति गन्तुं कश्चन पुत्रः अन्यस्मिन् नगरे वा अन्यस्मिन् देशे वा वसति अध्ययनार्थम्, अध्ययनं समाप्तं, मम पिता आमन्त्रणं न दत्तवान् इति कारणेन तत्र वसति वा सः? विनापि आमन्त्रणं देहकृतश्च केतनं मातापित्रोः गृहं प्रति गन्तुं शक्यते, गन्तव्यमेव। मम तु दक्षप्रजापतिः पिता, भवतः तु श्वशुरः इति कारणेन गुरुतुल्यः वर्तते। अतः गमने आमन्त्रणस्य आवश्यकता नास्ति इति सतीदेवी प्रतिपादयति। एवं तत्र धर्मशास्त्रविचारः दम्पत्योः मध्ये प्रवर्तते। तदा रुद्रदेवः वदति, अवश्यम् एतेषां गृहं प्रति गन्तव्यमेव आमन्त्रणं विनापि, किन्तु ते यदि अनुत्पादितदोषदृष्टयः यदि वयं गच्छामः, ते प्रीत्या अस्मान् स्वागतीकुर्युः। यदि तादृशी स्थितिः अस्ति, मया आमन्त्रणं न दत्तं तथापि अयं प्रेम्णा आगतः इति सौहार्देन ते स्वागतीकुर्युः। अयं न आगच्छेत् इति धिया एव अहम् आमन्त्रणं न दत्तवान्, तथापि अयम् आगतः इति ते क्रोधं न अनुभवेयुः। यदि तादृशी स्थितिः अस्ति तत्र न गन्तव्यमेव। यदि पितुः गृहं वा भवतु, गुरोः गृहं वा भवतु, यदि प्रेम्णा ते स्वागते कुर्वन्ति तत्र गन्तव्यं। यदि ते क्रुध्यन्ति, किमर्थं तत्र गमनम्? अतः मम तु एवं भाति, यदि वयं गच्छामः दक्षप्रजापतेः अध्वरं प्रति, वाजपेययागमण्डपं प्रति यदि गच्छामः, सः प्रेम्णा अस्मान् स्वागतीकरोति इति अहं न विश्वसिमि। नितरां सः क्रुध्येत्, अतः तत्र न गन्तव्यम्। यदा एतावत् कथयति रुद्रदेवः, तदा सतीदेवी अत्यन्तं क्रुद्धा सती पुनः आक्षेपं करोति, तर्हि अस्य सर्वस्यापि कलहः मूलं भवानेव इति आक्षेपति। कुतः? यदा दक्षप्रजापतिः सभायां प्रविष्टः, सर्वेपि उत्थाय स्वागती कृतवन्तः, तदा भवानपि यदि स्वागती कुर्यात् चेत् कलहस्य अवसरः एव नासीत् खलु। तदा रुद्रदेवः कथयति, कश्चन पुरुषः तस्मै च न ज्ञानिने श्रेष्ठाय वृद्धाय उत्थाय स्वागती करोति, आदरं प्रदर्शयति, अभिवादनं करोति इति चेत् तत्र तस्मै पुरुषाय इति न चिन्तनीयम्। गुहाशयायैव न देहमानिने, गुहाशयायैव न देहमानिने। सर्वत्र देहाभिमानिनः अस्य जीवस्य कृते नमस्कारः सर्वथा नास्त्येव। तत्र अंतर्यामी सन् भगवान् वर्तते, भगवतः अयं प्रणामः, भगवतः कृते अयम् आदरः।
तथा एव सर्वैरपि अस्माभिः चिन्तनीयम्। यः नमस्करोति यश्च नमस्क्रियते उभाभ्यामपि ताभ्याम् एवं चिन्तनीयम्। अहं नमस्करोमि अस्य पुरुषस्य अंतर्यामिणे परमात्मने नमस्करोमि। अयं मां नमस्करोति मदंतर्यामिणे नमस्करोति। नमस्कार अर्हता मयि नास्त्येव, यदि अस्ति भगवतः एव सः अधिकारः, सा अर्हता, सा योग्यता। मादृशस्य क्षुल्लक जीवस्य कथं वा तादृशः अधिकारः सिद्ध्यति इति यदा चिन्तनं भवति तदा तच्चिन्तनम् अत्युत्तमं चिन्तनं भविष्यति। एवं रीत्या आदरः, स्वागतं, नमस्कारः इत्यादयः तत्र कर्तव्याः। ऋग्वेदे कश्चन मन्त्रः वर्तते, अर्चत प्रार्चत प्रियमेधासो अर्चत अर्चन्तु पुत्रकाः उत पुरं न धृष्ण्वर्चत। अर्चत इत्युक्ते आराधनं कुर्वन्तु, प्रार्चत इतोपि अतिशयेन षोडशादि उपचारैः आराधनं कुर्वन्तु, अर्घ्यपाद्यादीनपि समर्पयन्तु, किन्तु उत पुरं न धृष्ण्वर्चत। शरीरं प्रति इदम् आराधनं न भवेत्, अथवा शरीर अभिमानिनः जीवस्य कृते अयम् उपचारः न भवेत्, किन्तु देहान्तर्यामिणे तस्य गुहाशयायैव इति किञ्चित् वाक्यं वर्तते। तस्य पुरुषस्य हृदय गुहायां यः परमात्मा वसति तस्मै अयं नमस्कारः, तस्मै अयम् आदरः। एतत् अस्माभिः सर्वथा चिन्तनीयम्। प्रसङ्गे चास्मिन् वीरराघव व्याख्याने अत्यन्तं सुन्दरं वचनमेकं मया दृष्टं, संगृह्य भवतां पुरतः निक्षिप्तं मया। वैष्णवो वैष्णवं दृष्ट्वा दण्डवत् प्रणवेद्भुवि। कश्चन विष्णुभक्तः अस्ति, अपरः कश्चन विष्णुभक्तः अस्ति। तर्हि यदि कश्चन विष्णुभक्तः अस्माकं पुरतः उपलभ्यते, दण्डवत् प्रणामः कर्तव्यः। कुतः? सः विष्णुभक्तः, तस्मिन् भक्ते भगवान् वसति इति धिया तत्र प्रणामः कर्तव्यः। परस्परं प्रणामादयः तत्र कर्तव्याः भवन्ति। भवतु, अहमपि अङ्गीकरोमि। सतीदेवी वदति, यद् भवता उक्तं तत् सर्वमपि अहम् अङ्गीकरोमि। अवश्यं नमस्कारः सत्कारो वा देहाभिमानिने जीवाय न भवन्ति, अंतर्यामिणे परमात्मने एव भवन्ति। तर्हि भवानपि तया एव भावनया दक्ष प्रजापतेः अंतर्यामी परमात्मा वर्तते, तस्मै अहं नमस्करोमि, तस्मै अहं स्वागतीकरोमि इति धिया किमर्थं भवान् न नमस्कृतवान् इति सतीदेवी पृच्छति। तदा रुद्रदेवः कथयति, भगवतः सन्निधानम् अवश्यं भवति। कुत्र भवति? यदि सः जीवः दोषरहितः भवति तदा भगवतः सन्निधानम्। यत्र कामक्रोधादयः अहङ्कारादयः दोषाः भवन्ति तत्र नूनं भगवान् न वसति। यत्र कुत्रचन आसने धूली वर्तते इति चिन्तयामः। धूली वर्तते चेत् अहं न तत्र उपविशामि। यदि धूली अस्ति, मृत्तिका अस्ति, अहमेव न उपविशामि, तर्हि अस्माकं हृदय मण्टपे सः भगवान् जगदीश्वरः कथं वा उपविशति? यतः तत्रापि धूली अस्ति खलु। अहङ्कारः, कामः, क्रोधः
इति एवमादिरूपः तत्र धूलीविशेषः यदा समुल्लसति कथं भगवान् तत्र उपविशेत्। यदा दक्ष प्रजापतिः सभामण्डपं प्रविशति तदा तस्य मनसि आसीत् सर्वेपि मां नमस्कुर्युः इति। यदि एषा भावना भवति, अहङ्कारः भवति, तदा तत्र भगवान् न वसति। अतः अहं तत्र अर्थात् दक्ष प्रजापतौ अहं न दृष्टवान् भगवन्तं। मम पुरतः साक्षात् चतुर्मुखः तत्र उपविष्टः आसीत्। तस्मिन् स्थिताय परमात्मने अहं नमस्कारं कृतवान्। सत्वे च तस्मिन् भगवान् वासुदेवो ह्यधोक्षजो मे नमसा विधीयते। तत्र अहं चतुर्मुखे ब्रह्मणि अहं भगवन्तं दृष्ट्वा भगवतः नमस्कारं कृतवान्, दक्ष प्रजापतयेन नमस्कारं कृतवान्। एतावत् पर्यन्तं कथयित्वा रुद्रदेवः वदति, मम वचनम् अनादृत्य यदि भवती इतः गमिष्यति तर्हि मंगलं न भविष्यति, कल्याणं तेन कर्मणा न भविष्यति। अस्य कारणं मम वचनम् अनादृतवती इति अहं न वदामि। यदि भवती तत्र गच्छति अवश्यं तत्र अपमाननं भवति। यत्र कुत्र वा अपमाननं भवतु तदा तादृशः खेदः न भवति। यदि बन्धुजनानां पुरतः बन्धुजनानां मध्ये अपमाननं भवति तच्च अपमानम् अस्मान् मरणपर्यन्तं नयति। तस्माद् अपमानादपि मरणं वरम् इति चिन्तयति लोकः। अतः संभावितस्य स्वजनात् पराभवः यदा ससद्यो मरणाय कल्पते। तर्हि किं कर्तव्यम् इदानीं? सुस्पष्टं पतिः पशुपतिः रुद्रदेवः कथयति, भवती मा गच्छतु, गमनेन तत्र कल्याणं न भवति, किन्तु मनः आकाङ्क्षते पितुः गृहं प्रति गन्तव्यम्। किं गन्तव्यम्? अत्रैव स्थातव्यम्। तस्याः मनः इदानीं दोला इव चलति, किन्तु अन्ते सा निश्चितवती, अहं पितुः गृहं प्रति गच्छामि। अतः पतिः इदानीं क्रुध्यति। अनन्तरं यदि अहम् आगत्य क्षमां याचे नूनं सः प्रसन्नः भवति इति निश्चित्य सा पितुः गृहं प्रति गच्छति। महानध्वरः, अनेके जनाः तत्र समवेताः। किन्तु यदि तत्र सतीदेवी गच्छति कोऽपि तत्र आदरं न प्रदर्शयति, कोऽपि न स्वागतीकरोति। तामागतां तत्र न कश्चनाद्रियत् विमानितां यज्ञकृतो भयाज्जनः। तत्रत्याः सर्वेपि एवं चिन्तयन्ति, दक्ष प्रजापतिः स्वपुत्र्यां सतीदेव्यां क्रुध्यति। यदि वयं सतीदेवीं स्वागतीकुर्मः सः नूनम् अस्मास्वपि क्रोधं भजते इति सर्वेपि विचिन्त्य न कोऽपि तया सह वार्तालापं करोति। किन्तु माता
किञ्चिदिव सम्भाषणं कृतवती तस्याः स्वसारः आगत्य सम्भाषणम् अकुर्वन् किन्तु तस्याः मनः न परितुष्यति यतः पिता दृष्ट्वापि न किञ्चित् वदति यदुक्तं स्वपतिना रुद्रदेवेन अयम् आदरेण स्वागतीकरोति इति अहं न चिन्तयामि सः नूनं क्रुध्यति अस्मान् दृष्ट्वा अतः न गन्तव्यम् इति यदुक्तवान् तत् पुनः तदेव वचनं तत्र स्मरति सतीदेवी एवमेव तत्र आहुति प्रदान सन्दर्भः आसीत् सर्वेपि आहुतिं ददति स्म तत्रत्याः ऋत्विजः किन्तु यदा रुद्रदेवाय आहुतेः प्रसङ्गः आसीत् रुद्रदेवाय तत्र आहुतिः न दत्ता कुतः साक्षात् दक्षप्रजापतिः एव शप्तवान् खलु अयन्तु देवयजने इन्द्रोपेन्द्रादिभिर्भवः सहभागं न लभताम् अस्य अद्य आरभ्य करिष्यमाणेषु यागेषु रुद्रदेवाय आहुतिः न प्रदेया इति साक्षात् दक्षप्रजापतिः एव आदिष्टवान् अस्ति अतः तत्र आहुतिः न दत्ता रुद्रदेवाय तादृशं यागं दृष्ट्वा अत्यन्तं क्रोधं भजते सतीदेवी किं वा कर्तव्यं तस्मिन् प्रसङ्गे स्वपितरं निन्दति अतः रुद्रदेवः अत्यन्तं सज्जनः कठोराणि वचनानि न कस्यापि कृते सः विसृजति न वदति अत्रैव पश्यन्तु आत्मानं यदा निन्दति आत्मने यदा शापं ददाति दक्षप्रजापतिः तत्तादृशाय दक्षप्रजापतेः कृते अपि रुद्रदेवः न कठोरवचनानि ब्रूते इति चेत् तस्य वैशिष्ट्यं किं तस्य सज्जनत्वं कीदृशम् इति अस्माभिः चिन्तनीयं भवति अतः सतीदेवी वदति यद्व्यक्षरं नाम गिरेरितं नृणां सकृत् प्रसंगात् अघमाशु हन्ति तत् द्व्यक्षरं नाम रुद्रदेवस्य नामानि यदि वयं स्मरामः सर्वाण्यपि नामानि द्व्यक्षराणि वर्तन्ते हरः शिवः मृडः रुद्रः इति एवं रीत्या प्रायः सर्वाण्यपि नामानि द्व्यक्षराणि वर्तन्ते तयोः द्वयोः अक्षरयोः उच्चारणेन सर्वे अपि दोषाः परिहृताः भवन्ति तत्तादृशं नाम भगवतः रुद्रदेवस्य नाम भवादृशः जनः एव तस्मिन् रुद्रदेवे क्रोधं भजते न अन्यः कश्चन रुद्रदेवस्य महिमानं तत्र भवन्तः अप्पय्य दीक्षित महोदयाः कुवलयानन्दे एवं वर्णयन्ति गुणदोषो बुधो गृह्णन् इन्दुक्ष्वेला विवेश्वरः शिरसा श्लाघते पूर्वं परं कंठे नियच्छति वयम् अस्मिन् संसारे भवामः चेत् कश्चन पुरुषः उपकारं करोति अपरः कोऽपि अपकारमपि करोति किन्तु मनुष्यस्य अयं स्वभावः सः उपकारं विस्मरति यः कोऽपि अपकारं कृतवांश्चेत् तम् अपकारं न कदापि विस्मरति सदा स्मरत्येव अयं मनुष्यस्य स्वभावः भवति किन्तु रुद्रदेवस्य स्वभावः विपरीतः वर्तते अतः समुद्रमथन प्रसंगे समुद्रः
रुद्रदेवाय वस्तुद्वयं ददाति। एकं विषं, यदत्र विषम् उत्पन्नं, विषमपि रुद्रदेवः स्वीकरोति। समुद्रमथनावसरे यः चन्द्रः उत्पन्नः, चन्द्रमपि रुद्रदेवः स्वीकरोति। तर्हि विषं दत्तम् इति कारणेन अपकारः कृतः समुद्रेण। चन्द्रः प्रदत्तः रुद्रदेवाय इति कारणेन उपकारोऽपि कृतः। किन्तु जनाः किं कुर्वन्ति? उपकारं विस्मरन्ति, अपकारं स्मरन्ति। रुद्रदेवः किं कृतवान् इति चेत् अपकारं न कस्मैचन प्रदर्शनीयम् इति कारणेन अन्तः निक्षिप्तवान्, विषम् अन्तः निक्षिप्तवान्। समुद्रराजेन यः उपकारः कृतः तं शिरसि धृत्वा प्रदर्शयति समुद्रराजः एवम् उपकारं कृतवान्। तर्हि अपकारं सः विस्मरति, उपकारं सदा स्मरति। न केवलं स्मरति, सर्वान् प्रति वदति, मम कृते समुद्रराजः एवं रीत्या उपकारं कृतवान्, चन्द्रं दत्तवान्। अयं विशेषः भवति सज्जनानां। तादृशः रुद्रदेवः। तर्हि किं कर्तव्यम् इदानीं? तत्र रुद्रदेवस्य निन्दनमपि भवति। अस्मदपेक्षया ये उत्तमाः जनाः, गुरुजनाः भवन्ति, वृद्धाः भवन्ति, वयोज्येष्ठाः भवन्ति, तान् प्रति यदि निन्दावचनं भवति तत् अस्माभिः न श्रोतव्यम् इति धर्मशास्त्रसम्मतः विषयः। ज्येष्ठानां, श्रेष्ठानां, वृद्धानां निन्दा न श्रोतव्या। तर्हि अत्र रुद्रदेवस्य निन्दा प्रचलति, निन्दा न श्रोतव्या। तदा किं कर्तव्यम् इति चेत्, यदि प्रतिरोधसामर्थ्यम् अस्मासु नास्ति तर्हि कर्णो पिधाय निरयात्। श्रोत्रे पिधाय ततः निर्गन्तव्यम्। यदि सामर्थ्यमस्ति, प्रतिरोधसामर्थ्यमस्ति तर्हि किं कर्तव्यम्? यः ज्येष्ठानां कृते निन्दां करोति खलु, तस्य जिह्वां प्रसार्य जिह्वायाः छेदनं कर्तव्यम् इति धर्मशास्त्रं प्रतिपादयति। तदेव भागवतेऽपि उक्तं, छिन्द्यात् प्रसह्य रुषतीम् असतीं प्रभुश्चेत्। यदि प्रभुः चेत्, सामर्थ्यमस्ति, भवान् समर्थः, तर्हि अवश्यं तत्र जिह्वां प्रसार्य जिह्वायाः छेदनं कर्तव्यं, यया च जिह्वया ज्येष्ठानां निन्दा कृता। तर्हि सतीदेवी जिह्वाच्छेदनं स्वपितुः कदापि न करोत्येव। तर्हि एकः अवकाशः वर्तते, कर्णो पिधाय पत्युः गृहं प्रति गन्तव्यम्। किन्तु पत्युः गृहं प्रति गन्तुम् इदानीं तस्याः आशा नास्ति, इच्छा नास्ति। कुतः इति चेत् रुद्रदेवः स्वपत्नीं सतीं कदापि सती इति नाम्ना न व्यवहरति स्म। सः प्रेम्णा सतीं दाक्षायणी इति व्यवहरति स्म, दाक्षायणी इति संबोधयति स्म। यदि एषा इदानीं गृहं प्रति गच्छति, रुद्रदेवः आह्वयति, दाक्षायणी आगच्छतु, अन्तः आगच्छतु, किं प्रवृत्तं तत्र इति अवश्यं सः पृच्छति। सः शान्तविग्रहः। तर्हि पार्वत्या सत्याः इदानीं स्वपत्युः मुखात् दाक्षायणी इति शब्दस्य श्रवणाय अपि उत्साहः नास्ति।
कुतः दाक्षायणी इति शब्दस्य अर्थः कः? दक्षस्य पुत्री। अहम् एतादृशस्य दुष्टस्य दक्षस्य पुत्री नास्मि। दाक्षायणी इति शब्दः मया कदापि मम पत्युः मुखात् इतः आरभ्य न श्रूयते। अतः अहं किं करोमि इति विचिन्त्य एकम् उपायं सः आलोचितवती। तत्रैव यागमण्डपे उपविश्य योगं कृत्वा स्वदेहे अग्निं स्वयमेव प्रज्वालयति। तेन च अग्निना तस्याः सत्याः देहः दग्धः भविष्यति। सद्यः प्रज्ज्वाल समाधिनाग्निना। योगमार्गेण स्वयं अग्निं सृष्ट्वा अग्नये स्वात्मानम् आहुतिं दत्तवती सतीदेवी। तत्रत्याः जनाः केचन अकथयन् महान् द्रोहः कृतः दक्षप्रजापतिना इति। अयं विषयः रुद्रदेवस्य कर्णपथम् आगतः। क्रुद्धः रुद्रदेवः स्वजटां भुवि अपातयत्। तदा कश्चन पुरुषः उत्पन्नः। अत्यन्तं शक्तिशाली पुरुषः सः वीरभद्रः। वीरभद्रः रुद्रगणेन साकं दक्षप्रजापतेः यागमण्डपं प्रविशति। समस्तमपि यागमण्डपं सः बभञ्ज। रुद्रगणाः तत्र प्रविष्टाः सर्वानपि पीडयन्ति तत्रत्यान्। ये केचन दक्षप्रजापतेः शापप्रदानावसरे हसन्ति, तेषां सर्वेषामपि इदानीं शिक्षा तत्र सञ्जाता। तत्र भृगोः श्मश्रूणि एते अच्छिनन्। एवं पूषा स्वदतः प्रदर्श अपहासम् अकरोत् इति कारणेन वीरभद्रः पूष्णः पूषा नामक देवतायाः दन्तान् सः नाशयति। एवं रीत्या तत्रत्याः पीडिताः रुद्रगणेन वीरभद्रेण च। साक्षात् इदानीं वीरभद्रः दक्षप्रजापतिं हन्तुम् एव उद्युक्तः वर्तते। किन्तु वीरभद्रेण तत् कार्यं न कृतम्। तत्र साक्षात् रुद्रदेवः एव आगच्छति। रुद्रदेवः अपि आदौ दक्षप्रजापतिं हन्तुं प्रयतते, तथापि हननं न जातम्। अन्ते रुद्रदेवेण निश्चितं यत् अस्मिन् यागे दक्षप्रजापतिं पशुरूपेण अहं बलिं करोमि इति विचिन्त्य आदौ दक्षप्रजापतेः कण्ठनिष्पीडनं कृत्वा वायुसंरोधम् अकरोत्। तदनन्तरं पशुरूपेण तस्य शिरश्छेदमपि अकरोत्। तदनन्तरं तत्र चतुर्मुखः आगच्छति। यदा एतत् सर्वं दक्षप्रजापतेः हननमपि जातं, तत् प्रायश्चित्तरूपेण तत्र रुद्रदेवः विष्णुदेवताकं यागं करोति। तेन प्रीतः महाविष्णुः अपि तत्र प्रादुर्भवति। प्रादुर्भूय तत्र बलिं प्रदातुं कश्चन अजः बद्धः आसीत् स्तम्भे।
आगतः महाविष्णुः सूचयति तस्य अजस्य शिरः रुद्रदेवस्य शरीरेण साकं योजयन्तु इति सूचयति। तदा दक्षप्रजापतिः अजस्य शीर्ष्णा पुनः जीवनं लभते। सः एवं कोऽपि पुरुषः निद्रया उत्थाय यदा उपविशति एवमेव निद्रया उत्थितः इव तत्र सः उपविष्टः। तदनन्तरं सः तेनैव शिरसा रुद्रदेवम् अभिवन्दते। कुतः इत्युक्ते मम तत् शिरः अहङ्कारपूर्णम् आसीत्। भवान् तस्य शिरसः छेदनं कृतवान् इति कारणेन मम इदानीम् अहङ्कारः नष्टः। इदानीं बस्तशिरः वर्तते। बस्तः इत्युक्ते अजशिरः। प्रायः सर्वेपि कथयन्ति अजशिरसि किमपि न भवति। कोऽपि पुरुषः मन्दः वर्तते चेत् तस्य शिरः अजशिरः इति कथयन्ति। यदा अहं किञ्चित् जानामि इति बुद्धिः भवति खलु तदा एव अहङ्कारः भवति। यदा सर्वमपि जानामि तथापि अहं किञ्चिदपि न जानामि इति यदा ज्ञानं भवति तदा अहङ्कारस्य अवकाशः न भवति। तर्हि अजस्य शिरसि किमपि ज्ञानं नास्ति। अतः कारणेन सर्वोपि अहङ्कारः इदानीं नष्टः। अतः दक्षप्रजापतिः रुद्रदेवम् अभिवन्दते, प्रार्थयते, भूयान् अनुग्रह अहो भवता कृतो मे। महान् अनुग्रहः रुद्रदेवेन कृतः। यतः पुनः सः तत् शिरः एव यदि भवति, पूर्वं यत् शिरः आसीत् दक्षप्रजापतेः मानुषं शिरः, यदि तच्छिरः एव आसीत् तदा दृप्तः अहम् एवमेव सज्जनानां कृते कठोरवचनानि, कियन्ति वा कठोरवचनानि अहं ब्रवीमि स्म। अतः तस्य शिरसः छेदनेन महान् अनुग्रहः कृतः। यथा सज्जनद्रोहः सज्जननिन्दा न भवेत् तादृशः अनुग्रहः मयि रुद्रदेवेन कृतः इति सः रुद्रदेवं प्रार्थयते। तत्र इदानीं त्रयः अपि देवाः समवेताः, ब्रह्मा विष्णुः रुद्रः। तस्मिन् अवसरे महाविष्णुः एवं कथयति, अहं ब्रह्मा च रुद्रश्च वयं सर्वे अपि अस्मासु ऐकमत्यं वर्तते। यः पुरुषः अस्मासु कलहः वर्तते अथवा अस्मासु वैरं वर्तते इति चिन्तयति सः अवश्यं मोक्षं न भजते इति महाविष्णुः तत्र आदिशति। त्रयाणाम् एकभावानां यो न पश्यति वैभिदां सर्वभूतात्मनां ब्रह्मन् सशान्तिम् अधिगच्छति। कुतः एतत् अद्यत्वे कथनीयम् इति चेत् लोके जनाः अधुनापि परस्परं कलहं कुर्वन्ति। वयं वैष्णवाः, वयं शैवानां गृहं प्रति न गच्छामः, शिवस्य मन्दिरं प्रति न गच्छामः। शैवाः चिन्तयन्ति वयं शैवाः पञ्चाक्षरी जप परायणाः भवामः, वयं विष्णुमन्दिरं प्रति कथं गच्छामः। वैष्णवान् अस्माकं गृहं प्रति कथम् आमन्त्रयामः। एवं रीत्या विचारं कुर्वन्ति। यदि एवं रीत्या ये केचन जनाः विचारं कुर्वन्ति, स्वदैवम् आराधयन्ति, परस्परं द्वेषं कुर्वन्तः, शैवाः वैष्णवेषु, वैष्णवाः शैवेषु परस्परं कलहं कुर्वन्तः, स्वदैवं स्व इष्टदैवं विष्णुं वा शिवं वा पूजयन्ति, तेषां जनानां कृते
कदापि मोक्षः न भवति यतः अस्मासु एव कलहः नास्ति किमर्थं भवन्तः कलहं कुर्वन्ति इति महाविष्णुः तत्र समवेतान् सर्वान् उपदिशति तद्व्याजेन अस्मानपि आधुनिकान् जनान् उपदिशति इति एतादृशम् अति अमूल्यं सन्देशं प्रतिपादयति बोधयति श्रीमद्भागवत महापुराणं या स्वदेहं दग्धवती सतीदेवी सा पुनः जन्मान्तरे हिमालयस्य पुत्रीरूपेण अवतरति तत्र तपश्चर्यां कृत्वा तेन च तपसा पुनः रुद्रदेवस्य पत्नी स्थानं भजते। एवं रीत्या स्वयंभुवमनोः याः तिस्रः कन्याः आसन् तासां वृत्तान्तं श्रावयित्वा इदानीं पुनः पुत्रसन्ततेः वृत्तान्तं श्रावयति मुनिः। स्वयंभुवमनोः कश्चन पुत्रः वर्तते उत्तानपादः। एषा कथा अत्यन्तं प्रसिद्धा। प्रायः ध्रुवस्य कथां सर्वेपि जानन्ति। उत्तानपादस्य द्वे पत्नी आस्तां सुरुचिः सुनीतिः। उत्तानपादस्य सुनीतौ अत्यन्तं प्रीतिः आसीत्। क्षम्यतां, सुरुचौ अत्यन्तं प्रीतिः आसीत्, सुनीतौ तादृशी प्रीतिः न आसीत्। तत्र सुनीतेः पुत्रः ध्रुवः, सुरुचेः पुत्रः उत्तमः। एकदा उत्तमः सुरुचेः पुत्रः उत्तमः स्वपितुः अंके उपविश्य क्रीडति स्म। तदा ध्रुवः पश्यति, अयमपि चिन्तयति, अहमपि तत्र गत्वा उत्तमेन साकं पितुः उत्संगे अहमपि क्रीडामि इति यदा सः तत्र पितुः उत्संगं प्रति गच्छति तदा सापत्नजननी सुरुचिः वारयति। सा एवं चिन्तितवती, यः पुत्रः इदानीं राज्ञः उत्संगे उपविशति सः एव अग्रे चक्रवर्ती भविष्यति। यदि अयं ध्रुवः अपि तत्र उपविशति तर्हि मम पुत्रस्य का स्थितिः भवेत् इति विचिन्त्य सा निवारयति ध्रुवकुमार। सा वदति, मम उदरे उत्पन्नस्यैव पुत्रस्य तत्र उपवेष्टुं महाराजस्य उत्संगे उपवेष्टुं योग्यता वर्तते न अन्यस्य इति अपमाननं कृत्वा सा प्रेषितवती। तदा ध्रुवः नूनम् अत्यन्तं दुःखितः सन् स्वमातुः सुनीतेः समीपं गच्छति। तदा तस्य स्थितिः कथमासीत्? मातुः सपत्न्याः सदुरुक्तिविद्धः श्वसन् दृशा दण्डहतो यथा हित्वा मिषन्तं पितरं सन्नवाचं जगाम मातुः प्ररुदन् सकाशम्। मातुः समीपं सः गच्छति, सापि एवम् उपदिशति स्वपुत्रम्, इदानीं तव सापत्नजननी सुरुचिः कठोराणि वचनानि उक्तवती इति कारणेन भवानपि तां मा निन्दतु, तस्याः निन्दनं न करोतु। कुतः इत्युक्ते सा वदति, मामङ्गलं तातपरेषु मंस्थाः भुङ्क्ते जनो यत् परदुःखदस्तत्
यः परेषां कृते कठोराणि वचनानि श्रावयति परेषां निन्दां करोति सः अवश्यं तस्य फलम् अनुभवति तस्य फलस्य दाता भगवान् सर्वसाक्षी वर्तते अतः अस्माभिः अमङ्गलानि वचनानि न वक्तव्यानि सुनीतेः स्थाने अपरा काचित् स्त्री अस्ति इति चिन्तयामः सा एव कथयति सा एव कठोरवचनानि ब्रूते सा एव निन्दति किन्तु न कदापि तथा न कर्तव्यं भवता इति उपदिष्टवती अवश्यम् इदानीं यदि भवान् तस्याः सुरुचेः चरणौ वन्दते सा अवसरं ददाति पितुः उत्संगे क्रीडितुम् अवसरं कल्पयति किन्तु तथा मा करोतु आराधय अधोक्षज पादपङ्कजं यदीच्छसेध्यासनमुत्तमो यथा आराधनं कर्तव्यं चेत् चरणौ वन्दनीयौ चेत् अवश्यं भगवतः श्रीमन्नारायणस्य चरणौ भवता वन्दनीयौ न अन्यस्य न अन्यस्याः स्त्रियः वा इति उपदिश्य स्वपुत्रं लघुबालकं ध्रुवं वनं प्रेषयति माता सुनीतिः वनं गच्छतु तपश्चर्यां करोतु भगवान् आस्ते सर्वसाक्षी सः प्रसन्नो भवति यदि कश्चन पुरुषः मनुष्यः प्रसन्नो भवति चेत् सः किं वा ददाति ददाति इत्येव चिन्तयामः कियत् पर्यन्तं तद् दृढं भवति अतः अवश्यं भवान् अरण्यं प्रति गच्छतु भगवान् भवते अनुग्रहं करोति इति उपदिश्य सा स्वपुत्रं प्रेषितवती अनन्तरं ध्रुवः तपश्चर्यां करोति तत्सर्वं कथमासीत् कथं सः तपश्चर्याम् अकरोत् इति इमे विषयाः अस्माभिः श्वः यदा मिलामः तदा अवलोकयामः तान् सर्वानपि इति उक्त्वा भवतः सर्वान् पुनः अभिवन्द्य धन्यवादान् समर्प्य मम वाचम् अत्रैव उपसंहरामि सर्वेभ्यो नमस्काराः नमो नमः।